सारणिकया स्वनिकादयः प्रमुच्यामि सर्वभूते पौराणिकः खलु सुतवाच नारदेन स्पष्टो भगवान् कमलापतीश्वरैरपि यथा सेवत्रश्च समाहिता एकदा नारदो योगी परा अनुग्रह कक्षाय पर्यटन विधिनां विलोक्यानं च मुक्तिलोके उपागतं लोकागदास्ता तत्र नारायणदेव शुक्लवर्णः चतुर्भुजं शङ्खचक्रगदा पद्मं वनमाला विभूषितं तद्दृष्ट्वा च देवदेवेशं स्तोत्रमुच्यते च नारदुवाच नमो वाग समसातीताय रूपाय अनन्तशक्ते आदिमध्य समाहिता निर्गुणाय गुणात्मिने सर्वेश्यादिभूतात्मने च श्रुतसंस्रोत विष्णुनारद स्मृत श्री भगवान् उवाच किमर्थमागतोऽसि त्वं किं ते मनसि वर्तते कथा यस्य ते मोहाय कृत्वा वदामि ते च व्रतमस्ति महत्पुण्यं स्वर्गे मृत्ये च दुर्लभं तव स्नेहास्य विप्रप्रकाशकृते धुनां च सत्यनारायणदेवस्य व्रतं सम्यग् विधानतः कृत्वा सदसुखं च भुक्त्वा परत्र मोक्षमुक्तं च इत्युक्ता भगवद्वाक्यं नारदो मुनिरब्रवीतः नारदुवाच किं फलं किं विधानं च व्रतं केनेव तद्व्रतं तत्सर्वविस्तारादि ब्रूहि कदा कार्यव्रत प्रभु श्रीभगवानुवाच दुःख शोकादिशमनं च धनधान्यादिकप्रवर्तनं च सौभाग्यसन्ततिकारं सर्वत्र विजयप्रदं यस्मिन् कस्मिन् दिने मृत्यो वृत्ति सदा समन्वितं सत्यनारायणदेवः यचेह निशामुखे तोरणयादि च कर्तव्य कदली शम्भामण्डलितः पंचभिः कलशैर्युक्ते ध्वजे शारी समन्वितः जलपूर्णसररत्ने च पूगीफलं समन्वितः भूषितं पुण्यमालासि सप्तधान्यवति छायते पट्टवस्त्रे नानावस्त्रविचित्रिते चन्दनादि सुगन्ध तथैव गगनमण्डलातः शङ्खवेतस्यं च वचसि नानामङ्गलायुक्तं कर्तव्य निज सज्जसे सन्ध्यायां नियम कृत्वा दत्तवान् पूर्वकं च प्रातरूपाय मेधावी स्नातचारकं च तदनु प्रतीकामिति स्वर्ण प्रतिभा शुभकृतिं च कार्येद वित्तमानीनं स्थापिते च यथाविधि पञ्चामृतो वसो वस्त्रयुग्मे परिवेष्टिते ताम्रपात्रेषु विनश्यस्यः स्थापितेत प्रतिभा शुभं च प्रतिष्ठा च सुकृन्ते स्वस्ति वाचनपूर्वकं च चन्दनेन सुगन्धेन पुष्पे कलोद्भव फलं धूपदीपनैवेद्य ताम्बूलं सफले शुभे ब्राह्मणेश्च बान्धवे सहितो धर्मतत्पर नैवेद्यं भक्तितो ददात सम्पाद भक्तलक्षणं च रम्भाफलं घृतशीरं गोधूमस्य चूर्णकं च भावेशाली चूर्णं वा शर्करा च गुड़ तथा सम्पाद सर्वभक्ष्याणि च कीकृत्य निवेदितः विप्राय दक्षिणा ददात कथा श्रुत्वा जनै सह ततश्च बन्धुभिः सार्ध विप्राश्च प्रतिपूज्यते प्रसादं भक्ष्यते च भक्त्यामृत गीतारिचरितः ततश्च स्वगृहे गच्छेत सत्यनारायण स्मृतः एवं कृते मनुष्याणां वाञ्छा सिद्धिर्भवेति ध्रुवं विशेषतः कलियुगे लघुपायो अस्मि भूतले च इति स्कंदपुराणे चतुर्दश महात्मे रेवाखंडे श्री सत्यनारायण देव प्रथम अध्याय बोलो सत्यदेव स्वामी की दुखिताते वे वही उपायं यदि जानासि कृपया कथं प्रभो वृद्ध ब्राह्मण उवाच सत्यनारायण विष्णुवान् सीताफलप्रदं च तस्य त्वं पूजनं विप्र कुरुष्व व्रतमुत्तमं यत् कृत्वा सर्वदुःखेभ्यो मुक्ति भवति मानव विधानं च व्रतस्यामि विप्राय भाषितं सत्यनारायणो वृद्ध स्तरेव धीयत तदव्रतं शङ्कारिसिते यदु ब्राह्मणेभ्य इति संक्षिप्त विप्रायो रात्रिनिद्राद् न लब्धवान् ततः प्रातः समुत्थाय सत्यनारायणाव्रतं करिष्यमे इति सङ्कल्प भिक्षार्थमागतः द्विजम् तस्मिन्नेव दिने विप्र प्रचुर द्रव्यमाप्नुवात तेनैव बन्धुभिः सार्ध सत्यस्य व्रतमाचरणं च सर्वदुःख विनिर्मुक्तो सर्वसम्पत्समन्वितं च बभूव सः द्विजश्रेष्ठो व्रतस्याभव प्रभावतः ततः प्रभृति काले च मासि मासि कृतव्रतम् एवं नारायणदेवस्य व्रतं कृत्वा द्विजोत्तमं च सर्वपाप विनिर्मुक्तो दुर्लभो मोक्षमाप्नुवातः व्रतमस्य यदा विप्रः पृथिव्यां सञ्चरास्ता तथैव सर्वदुःखश्च मनुष्यानिविष्ट एवं नारायणेनोक्त नारदाय महात्मने च
ततः कथया कथ तत्कथितं विप्रा किमर्थ कथितं ते ऋषिवाचः तस्माद् विप्रायकेनं पृथिव्यां चरिते मुने श्रुतमिच्छामि श्रद्धास्माकं प्रजायते श्रुतवाचः शृणुज मुनयः सर्वे व्रतं येन कृतं भुवि एकदा स द्विजवारो यथा विस्तरै बन्धुभिः स्वजनैः सार्धं व्रतः क्रतुः समुद्भता एतस्मन्तरे काले काष्ठकेता समागतः वै काष्ठा च संस्थाप्य विप्राय गृहमायायो प्रश्नाया पीडिताया च दृष्ट्वा विप्रे कृतं व्रतं च प्राणिपद्य द्विजं प्राह किमिदं क्रियते त्वया कृतं किं फलमाप्नोति विस्ताराद्वृतमे प्रभो विप्रुवाच सत्यनारायणदेवस्य व्रतं सर्वेप्सितः फलप्रदं तस्य प्रसादमात्रेण सर्वधनधान्यादिकं च तस्मादेतदं व्रतं ज्ञात्वा काष्ठकेता निहिता पापो जलं प्रसादं च भुक्त्वा च नगरं ययो सत्यनारायणदेव मनसा इत्यस्ति काष्ठविक्रयतो ग्रामे प्राप्यते च धनागमं च तेनैव सत्यदेवस्य करिष्ये व्रतमुत्तमम् इति संचित्त मनसा काष्ठक्रेता तु समस्तते च जगाम नगरे रम्ये धनिनं यत्र संस्थिता तद्दिने काष्ठमूल्यं च द्विगुणा प्राप्तवान् सो ततः प्रसन्नहृदय सुवक्तं च कदलीफलं शर्कराघृतं दुग्धं च गोधूमश्च चूर्णकं कृतेव सम्पादनं च गृहीत्वा स्वगृहे ययो ततो बन्धुया समायुः चकार विधिनं व्रतं च तद्व्रतस्य प्रभावेण च धनपुत्रानभिहित इह लोके सुखभुक्ता चान्ते सत्यपुराययो च श्रीस्कन्दपुराणे चतुर्विंशसाहित्ये अथ रेवाखण्डे सत्यनारायणः द्वितीय अध्याय सम्बोधयति सत्यदेव दिने दिने धनं दत्त्वा